Ganapatigum havamahe kavim kavinamupamasravastamam Jeshtharajam brahmanam brahmanaspata anashrunvan nuti vissi dasadanam Sri Mahaganadhipataye namaha Sri Sivasahasranamastotra ratnapidhika Vande Shambhumumapatim Suragurum Vande Jagatkaranam Vande Pannagabhushanam Mrugadharam Vande Pasunam Patim Vande Surya Shashanka Vanhinayanam Vande Mukunda Priyam Vande Bhakta Janasrayancha Varadam Vande Sivam Shankaram Vasudevaha tatasaprayato bhutva mamatata yudhishthira pranjalikpraha viprashirnama sangrahamaditaha upamanyuhu brahma proktair rushi proktair veda vedanga sambhavai sarva lokeshu vikhyatam stutyam stoshyaminamabhihi Mahadhirvihitai satyai siddhai sarvardha sadhakai Rushina tandina bhaktya kutair veda kutatmana Yathoktai sadhu bhikhyatair munibhistatva darshibhihi Pravaram pradhamam svargyam sarva bhutahitam shubham Shrutai sarvatra jagati brahma loka avataritai Satyaistatparamam brahma brahma proktais sanatanam Vakshye yadupulasreshtha shrunushvabahito mama Varayainam bhavam devam bhaktasvam parameswaram Tena te shravayishyami yattat brahma sanatanam Nasakyam vistaratrusnam vaktum sharvasya kenachitu Yukte napi vibhuti namapi varshasetairavi Yasyadi madhyamanta nigamyante nasurairavi Kastasya shaknuyatvaktum gunan kasnyena madhava Kintu devasya mahatas sankshiktartha padaksharam Shaktitascharitam vakshye prasadattasya dhimataha Aprapyatutato nubhyam nasakyastotumishvaraha Yadatenabhyanubhyatastuto vaisatadamaya Anadinidhanasyaham jagadyoner mahatmanaha Namnam kinchit samuddesham vakshyam yavyakta yoginaha Varadasya varenyasya vishvarupasya dhimataha Srunu namnanchayam krishna yaduktam padmayonina Dashanama sahasrani yanyaha prepitamaha Tani nirmachya manasa dadno dhrutamivodhrutam Gire saram yatha hema pushpa saram yatha madhu Dhrutat saram yatha mandam tathaitat saramudhrutam Sarva Baba Bahamidam Chetur Veda Samanvitam Prayatne Nadhigam Tavyam Dharyam Chaprayatatmana Mangalyam Paushtikam Chaiva Rakshognam Pavanam Mahat Idam Bhaktaya Dhatavyam Shreddhaya Nastikaya Cha Nasreddhadhana Rupaya Nastikaya Jitatmane Yaschabhyasuyate devam karanatmanamishvaram Sakrishna narakandhyati sahapurvai sahatmajai Idam dhyanamidam yogamidam jheyamanuttamam Idam japyamidam jnanam rahasyamidamuttamam Yangnyatvahyantakalepi gachheta paramangatim Pavitram mangalam medhyam kalyanamidamuttamam
इदं ब्रह्मा पुरा कृत्वा सर्वलोक पितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप तेन तण्डीकृतोऽभवत् स्वर्गाच्चैवात्र भूलोकम् तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमम् स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् तेजसामपि यत्तेजस्तपसामपि यत्तपः शान्तानामपि यश्शान्तोद्युतीनामपि याद्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणामपि यस्पृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि यो योगी कारणानाम् च कारणम् यतो लोकाः सम्भवन्ति सम्भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामि ततेजसः अष्टोत्तरसहस्रम् तु नाम्नाम् सर्वस्य मे शृणु यच्छ्रुत्वा मनुजम् व्याघ्र सर्वान् कामानवाप्स्यसि इति श्रीशिवसहस्रनामस्तोत्ररत्नपीठिका समाप्ता। अथ श्रीशिवसहस्रनामस्तोत्ररत्नम् ॐ स्थिरस्थानुः प्रभुर्देवः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशा महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः पवित्रम् च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयम्भूतादिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यस्य निःकेतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तोलयः कर्ता मृगबाणार्पणो नखः महातपा घोरतपा अधीनो दीनसाधकः संवत्सरकलो मन्त्रः प्रमाणम् परमम् तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयम् श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः कामयेव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणहस्तः कपालवान् अशनीशतघ्नी खड्गी पट्टसी चायुधी महान् शुभहस्तः सुरूपश्च तेजस्तेजस्करो निधिः
उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च सृकालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटश्चीरपाशाश्च रुद्रः सेनापतिर्विभुः नक्तम् च रोहश्चरश्च तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचन्माम्बराकृतः कालयोगी महानाथः सर्वकामश्च पुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः महाघोरतपाशूरो नित्यो नीहो निरालयः सहस्रहस्तो विजयो व्यवसायो ह्यतमृतः अमर्षणो मर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थोदितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधवृक्षकर्णस्थिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनम् सिद्धिः सर्वविग्रह एव च सिखी मुण्डी जटी ज्वाली मूर्तियो मूर्धको बली वैष्णवः प्रजवीताली खेली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेघजोबलचारी च महीचारी स्तुतस्तथा सर्वतूर्यविनोदी च सर्ववाद्यपरिग्रहः व्यालरूपो गुहावासी ग्रहमाली तरङ्गवित् त्रिदशः कालदृक्कर्म सर्वबन्धविमोचनः बन्धनस्वसुरेन्द्राणाम् युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो ह्यतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहरिः सर्वकामदः सर्वकालप्रमादश्च सुबलो बलरूपभृत् सर्वकामप्रदश्चैव सर्वतः सर्वतोमुखः आकाशनिर्विरूपश्च निपातो ह्यवशः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः प्लक्षी च प्लक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यस्मर्थोऽर्थकरो यशः
वामदेवश्च वामश्च प्राग्दक्षिण उदङ्मुखः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विश्रम्भो चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसमो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तम् च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोधनिशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरम् परमम् ब्रह्म बलवान् शक्त एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रचित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः वृषभः शङ्करो नित्यम् वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियम् सर्वदेहिनाम् महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महाभक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः दण्डलीमेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य रुक्सहस्रामिते क्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिस्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तङ्कलिश्च कालश्च मकरः कालपूजितः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तङ्कलिश्च कालश्च मकरः कालपूजितः सगणो गणकालश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गुणः
लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रीशुक्लसम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्ताक्ष्यः सुविज्ञेयः सुशारदः परश्वधायुधो देवो ह्यनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेताजलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिरो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारिः स कामारिर्महादंशो महायुधः बहुधा निन्दितः सर्वः शङ्करश्चन्द्रशेखरः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्नो निलाभश्च चेतितानो हरिस्तथा अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगोवायुरर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वन्न विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निरो नरः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो गर्भचारी सर्वेषाम् प्राणिनाम् पतिः देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालः कालो लोकहितस्तनुः साराङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः वर्धितः सर्वभूतानाम् निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मरिमान् दक्षः सत्कृतश्च युगाधिपः गोपाली गोपतिग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपः सक्तोरतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो ह्यदि वृद्धो गुणाधिकः नित्य आत्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढस्य सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः
samamna yo samamna yastirtha devo maharathaha nirjivo jivano mantrasyubhaksho bahukarkashaha ratna prabhuto raktanko maharna vanipanavit mulam vishalo yamruto vyakta vyaktastapo nidhihi Arohanodhirohasya siladhari mahayashah Sena kalpo mahakalpo yogo yogakaro harihi Yuga rupo maharupo mahanagahano madhah Nyaya nirvahanah padah pandito yachalopamaha Bahumano mahamalasya sihari sulojanaha Vistaro lavana kupas triyugas saphalodayah Trinetrascha vishannango mani viddho jagadharah Bindur visargas sumukhas sharas sarvayudhas sahah Nivedanas sukhajatas sugandharo mahadhanuh Gandhasali cha bhagavan uthanas sarvakarmanam Manthano bahudo vayus sakalas sarvalochanah Talastalah karasthali udhasamhanano mahan Chhatram suchhatro vikhyato lokas sarvasrayakramah Mundo virupo vikruto dandi kundi vikurvanah Haryakshah kakubho vajri satajihvas sahasrapat Sahasramurdha Devendras Sarva Deva Mayo Guru Sahasrabahu Sarvanga Saranya Sarva Loka Krit Pavitram Trikakun Mantra Kanishta Krishna Pingala Brahma Danda Vinirmata Satagni Pasha Shaktiman Padma Garbho Mahagarbho Brahma Garbho Jalodbhavaha Gavastim Brahma Krut Brahma Brahma Vir Brahmano Gatihi Anantarupas Chaikatma Trigma Teja Swayam Huvaha Urdhagatma Pasupatir Vata Ramha Manojavaha Chandani Padma Nadagra Surabhyuttarano Naraha Kannikara Mahasragdi Nila Maulih Pinakabhrut Umapatirumakanto janhavi bhrudumadhavaha Varo vararho varato varenyasumahasvanaha Mahaprasado damanasitruha svetapingalaha Pritatma paramatma cha prayatatma pradhanadhrut Sarvaparshvamukhastriyaksho dharmasadharano varaha Chara charatma sukshmatma amruko govrusheswaraha Sadhyar shirvasuraditya vivasvan savitamurtaha Yasas sargyasu sankhepo vistarah paryayonaraha Rudus samvatsaromasah pakshas sankhyasamapanaha Kala kashthalava matra muhurtaha chapakshanaha Vishvakshetram prajabijam lingamajyas sunirgamah Sarasadhyaktam avyaktam pita mata pita mahah Svargadvaram prajadvaram mokshadvaram trivishtapam Nirvanam hladanam chaiva brahmalokah paragatih Devasuravinirmata devasuraparayanah Devasura Gurudevo Devasura Namaskrutaha Devasura Mahamatro Devasura Ganasreyaha Devasura Ganadhyaksho Devasura Ganagrani Devadidevo Devarshir Devasura Varapradaha Devasureshvaro Vishvo Devasura Maheshvaraha Sarva Deva Mayochintyo Devatatmatma Sambhavaha Udhvirtri vikramo vaidyo virajo nirajo maraha Idyo hastishvaro vyagbro deva simho nararshabaha Vibhudho gravana sukshmas sarva devastapo mayaha Suyuktasho mano vajri papanam bravo vyayaha Guha kanto nijas sargah pavitram sarva pavanaha
శృంగీ శృంగ ప్రియో బభ్రూరాజ రాజో నిరామయ అభిరామస్ సురగణో విరామస్ సర్వసాధన లలాటాక్షో విశ్వదేవో హరిణో బ్రహ్మవర్చస స్థావరాణాం పతిశ్చైవ నియమేంద్రియవర్ధన సిద్ధార్థ సిద్ధభూతార్థో చింత్య సత్యవ్రతశుచిః వ్రతాధిపః పరం బ్రహ్మ భక్తానుగ్రహకారకః విముక్తో ముక్తతేజాశ్చ శ్రీమాన్ శ్రీవర్ధనో జగత్ యథా ప్రధానం భగవానితి భక్త్యాస్తుతో మయా యన్న బ్రహ్మాదయో దేవా విదుస్తత్వేన నర్షయః స్తోతవ్యమర్జ్యం వంద్యం చ కస్తోష్యతి జగత్పతిం భక్త్యా త్వేవం పురస్కృత్య మయా యజ్ఞపతిర్విభుః తతోభ్యనుజ్ఞాం సంప్రాప్య స్తుతో మదిమతాంబరః శివమేభిః స్తువం దేవం నామభిః పుష్టివర్ధనైః నిత్యయుక్తశుచిర్భూతః ప్రాప్నోత్యాత్మానమాత్మనా ఏతద్ధి పరమం బ్రహ్మ పరం బ్రహ్మాధిగచ్చతి ఋషయశ్చైవ దేవాశ్చ స్తువంత్యేతేన తత్పరాః స్తూయమానో మహాదేవ స్తుష్యతే నియతాత్మభిః భక్తానుకంపీ భగవానాత్మసంస్థాకరో విభుః తథైవ చ మనుష్యేషు యే మనుష్యా ప్రధానతః ఆస్తికా శ్రద్ధధానాశ్చ బహుభిర్జన్మభిస్తవైః భక్త్యా హ్యనన్యమీశానం పరం దేవం సనాతనం కర్మణా మనసా వాచా భావేనామిత తేజసః శయానా జాగ్రమాణాశ్చ వ్రజన్నుపవిశంస్తథా ఉన్మిషం నిమిషంశ్చైవ చింతయంతః పునః పునః శృణ్వంతః శ్రావయంతశ్చ కథయంతశ్చ తే భవన్ స్తువంతః స్తూయమానాశ్చ పుష్యంతి చ రమంతి చ జన్మకోటిసహస్రేషు నానా సంసారయోనిషు జంతోర్విగత పాపస్య భవే భక్తిః ప్రజాయతే ఉత్పన్నా చ భవే భక్తిరనన్యా సర్వభావతః భావినః కారణం చాస్య సర్వముక్తస్య సర్వదా ఏతద్దేవేషు దుష్ప్రాపం మనుష్యేషు నలభ్యతే నిర్విఘ్నా నిర్మలా రుద్రే భక్తిరవ్యభిచారిణీ తస్యైవ చ ప్రసాదేన భక్తిరుత్పద్యతే నృణాం యేన యాంతి పరాం సిద్ధిం తద్భావగతచేతసః యే సర్వభావానుగతాః ప్రపద్యంతే మహేశ్వరం ప్రపన్నవత్సలో దేవః సంసారార్తాన్ సముద్ధరేత్ ఏవమన్యేన కుర్వంతి దేవాః సంసారమోచనం మనుష్యాణామృతే దేవం నాన్యా శక్తిస్తపోబలం ఇది తేనేంద్రకల్పేన భగవాన్ సదసత్పతిః కృత్తివాసాస్తుతః కృష్ణతండినా శుభబుద్ధినా స్తవమేతం భగవతో బ్రహ్మా స్వయమధారయత్ గీయతే చ న బుధ్యేత బ్రహ్మ శంకర సన్నిధౌ ఇదం పుణ్యం పవిత్రం చ సర్వదా పాపనాశనం యోగదం మోక్షదం చైవ స్వర్గదం తోషదం తథా ఏవమేతత్ పఠంతే య ఏక భక్త్యా తు శంకరే యా గతిః సాంఖ్య యోగానాం భజంతే తాం గతిం తథా స్తవమేనం ప్రయత్నేన సదా రుద్రస్య సన్నిధౌ అబ్దమేకం చరేద్భక్తః ప్రాప్నుయాదీప్సితం ఫలం ఏతద్రహస్యం పరమం బ్రహ్మణో హృది సంస్థితం బ్రహ్మా ప్రోవాచ శక్రాయ శక్రః ప్రోవాచ మృత్యవే మృత్యుః ప్రోవాచ రుద్రేభ్యో రుద్రేభ్యస్తండిమాగమత్ మహతా తపసా ప్రాప్తం తండినా బ్రహ్మ సద్మని తండ్రిః ప్రోవాచ శుక్రాయ గౌతమాయ చ భార్గవ వైవస్వతాయ మనవే గౌతమః ప్రాహ మాధవ నారాయణాయ సాధ్యాయ మనురిష్టాయ ధీమతే యమాయ ప్రాహ భగవాన్ సాధ్యో నారాయణోచ్యుతః నాచికేతాయ భగవానాహ వైవస్వతో యమః మార్కండేయాయ వార్ష్ణేయ నాచికేతోభ్యభాషత
मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाह्यहमित्रघ्नस्तवम् दद्याम् ह्यभिश्रुतम् स्वर्ग्यमारोग्यमायुष्यम् धन्यम् वेदेन संहितम् नास्य विघ्नम् विकुर्वन्ति दानवा यक्षराक्षसाः पिशाचाया तु धाना वा गुह्यका भुजगा अपि यः पठेत शुचिः सार्थम् ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षम् तु सोऽश्वमेधफलम् लभेत् इति श्रीमन्महाभारते आनुशासनिकपर्वणि श्रीशिवसहस्रनामस्तोत्ररत्नकथनम् नाम सप्तदशोऽध्यायः श्रीशिवसहस्रनामस्तोत्ररत्नम् समाप्तम्। अथ श्रीशिवाष्टोत्तरशतनामस्तोत्रम्। शिवो महेश्वरशम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करशूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः शर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारिरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो धूलितविग्रहः सामप्रियस्वरमयस्त्रयी मूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चभक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिष्ठानुरहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृणः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरोहरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोनन्तस्तारकः परमेश्वरः एवम् श्रीशम्भुदेवस्य नाम्नामष्टोत्तरम् शतम्। श्रीशिवाष्टोत्तरशतनामस्तोत्र